श्रीरुद्रचमकं तृतीय अनुवाक। शं च मे शं च मे शं च मे मयश्च मे मयश्च मे मयश्च मे प्रियं च मे प्रियं च मे प्रियं च मे नुकामश्च मे नुकामश्च मे नुकामश्च मे कामश्च मे कामश्च मे कामश्च मे सौमनसश्च मे सौमनसश्च मे सौमनसश्च मे भद्रं च मे भद्रं च मे भद्रं च मे श्रेयश्च मे श्रेयश्च मे श्रेयश्च मे वस्यश्च मे वस्यश्च मे वस्यश्च मे यशश्च मे यशश्च मे यशश्च मे भगश्च मे भगश्च मे भगश्च मे द्रविणं च मे द्रविणं च मे द्रविणं च मे यन्ता च मे यन्ता च मे यन्ता च मे धर्ता च मे धर्ता च मे धर्ता च मे क्षेमश्च मे क्षेमश्च मे क्षेमश्च मे धृतिश्च मे धृतिश्च मे धृतिश्च मे विश्वं च मे विश्वं च मे विश्वं च मे महश्च मे महश्च मे महश्च मे संविच्च मे संविच्च मे संविच्च मे ज्ञात्रं च मे ज्ञात्रं च मे ज्ञात्रं च मे सूश्च मे सूश्च मे सूश्च मे प्रसूश्च मे प्रसूश्च मे प्रसूश्च मे क्षीरं च मे क्षीरं च मे क्षीरं च मे लयश्च मऋतं च मे लयश्च मरितं च मे लयश्च मरितं च मे मृतं च मे मृतं च मे मृतं च मे यक्ष्मं च मे यक्ष्मं च मे यक्ष्मं च मे नामयच्च मे नामयच्च मे नामयच्च मे जीवातुश्च मे जीवातुश्च मे जीवातुश्च मे दीर्घायुत्वं च मे दीर्घायुत्वं च मे दीर्घायुत्वं च मे न मित्रं च मे न मित्रं च मे न मित्रं च मे भयं च मे भयं च मे भयं च मे सुगं च मे सुगं च मे सुगं च मे शयनं च मे शयनं च मे शयनं च मे सूषा च मे सूषा च मे सूषा च मे सुदिनं च मे सुदिनं च मे सुदिनं च मे शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे